ॐ श्री केदार सहस्रनाम स्तोत्रम्। श्री गणेशाय नमः। श्री केदारनाथाय नमः। श्री दक्षिणामूर्तये नमः। श्री रवलनाथाय नमः। कदाचित् सञ्चरन् योगी जामदग्न्याश्रमागतः सत्कृतस्नेन तं प्राहद् लक्षणं मधुरया गिरा। मुनेरवलनाथस्य रत्नाचलनिवासिनः सहस्रनाम स्तोत्रं मे कथयस्व सविस्तरे। एवं स योगिना पृष्टो जामदग्न्यरुवाच तं त्वया रवलनाथस्य यत्पृष्ठो मङ्गलप्रदं सहस्रनाम स्तोत्रं ते शृणुष्व वदतो मम। अस्य श्रीकेदार सहस्रनाम स्तोत्रमन्त्रस्य जामदग्न्य ऋषिः, अनुष्टुप् छन्दः, श्रीरवलनाथ परमात्मा देवता, श्रीरवलनाथ प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ न्यासः। ॐ रं अङ्गुष्ठाभ्यां नमः। ॐ वं तर्जनीभ्यां नमः। ॐ लं मध्यमाभ्यां नमः। ॐ नं अनामिकाभ्यां नमः। ॐ वं कनिष्ठिकाभ्यां नमः। ॐ लं करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ रं हृदयाय नमः। ॐ वं शिरसे स्वाहा। ॐ लं शिखायै वषट्। ॐ नं कवचाय हुं। ॐ वं नेत्रत्रयाय वौषट्। ॐ यं अस्त्राय फट्। अथ ध्यानम्। ध्यायेद्देवं परेशं त्रिगुणगुणमयं ज्योतिरूपस्वरूपं वामे पात्रं त्रिशूलं डमरुगसहितं खड्गदक्षे विराजं शेषारूढं सुरेशं क्रमणपदयुगं भक्तकारुण्यगम्यं सर्वाङ्गे लिङ्गभूषम् उपवितसहितं नाथमार्गाधिपत्यं दैत्यघ्नं भक्तपालं सकलमघहरं ज्ञानमानन्दचित्तं सर्वार्थं सर्वरूपं अगुणसगुणदं श्रीपदं नाथरूपं। शेषारूढो भवेद्विष्णु त्रिशूली शिवरूपधृत् उपवीति भवेद्ब्रह्मा खड्गशक्ति समन्वितः सर्वदेवमयी मूर्तिः सर्वाराध्य स्वरूपवान् सर्वाचरण मार्गाणां सर्वकर्म फलप्रदः हेतुभूत शरीरस्थं हेतुसाधनवर्जितम् अहैतुक सदानन्दं श्रीनाथ प्रकृतीश्वरम्। अथ सहस्रनाम स्तोत्रम्। ॐ श्रीनाथो रेणुकानाथो जगन्नाथो जगाश्रयः श्रीगुरुर्गुरुगम्यश्च गुरुरूपो कृपानिधिः गणेशो गणनाथश्च गणपूज्यो गणाश्रयः पीठेशोपीठरूपस्थो पीठपूज्यो सुखावह भैरवो भैरव श्रेष्ठो भैरवायुधधारकः सिद्धिः सिद्धिप्रदः साध्यः सिद्धमण्डलपूजितः बटुरूपो बटुस्वामिन् बटुपालनकारणः पदरूपो पदप्राप्तो पदेशः पदनायकः दूतकर्मो दूतनाथः शाम्भवः शङ्करप्रदः वीरो वीरप्रदः शूरो वीरेशो वरदायकः वीरनाथो वीररूपो वीर आयुधधारकः चतुराश्रमनिष्ठश्च चतुरमूर्तिश्चतुर्भुजः षष्ठीशो घण्टिकारूपः फलसङ्केतवर्धकः नवनाथो नवाङ्कस्थो नवचक्रेश्वरो विभुः वीरावलीप्रियः शान्तो युद्धविक्रमदर्शकः पञ्चपञ्चकतत्त्वस्थ तत्त्वातीतस्वरूपकः श्रीमन्तः श्रीकलानाथः श्रेयदः श्रेयवानिधिः मालाधरो मुनिश्रेष्ठो मुनिमानसहंसकः मन्त्रराजो मन्त्ररूपो मन्त्रपुण्यफलप्रदः गुरुमण्डलरूपस्थो गुरुमण्डलकारणः तिथिमण्डलरूपश्च वृद्धिक्षयविवर्जितः तिथिरूपस्तिथिप्रीतः तिथिलावण्यसुन्दरः। प्रथमः प्रथमाकारो द्वितीयः शक्तिसंयुतः। गुणत्रय तृतीयासौ युगरूप चतुर्थकः। पञ्चभूतात्मसाक्षीशो ऋतुषड्गुणभावनः। सप्तधातुस्वरूपश्च अष्टमः अष्टसिद्धिदः। नवनाद नवम्यस्थो दशदिग्रूपधारकः। रुद्र एकादशकारो द्वादशादित्यदीपगः। सर्वसिद्धित्रयोदश्यो मनुरूप चतुर्दशः। पूर्णरूप त्रिपञ्चस्थः त्रिपञ्चातीतमानसः। रकारो ब्रह्मरूपश्च वकारो विष्णुरव्ययः। लकार शिवरूपौ सौ श्रीनाथ प्रकृतीश्वरः। अकारादिक्षकारान्त वर्णसङ्करमन्त्रगः। व्यञ्जनो व्यञ्जनातीतो विसर्गः स्वरभूषणः। अनन्तः अव्ययस्त्वाद्या आदिशक्तिवरप्रदः। आनन्द आद्यसंस्थान आद्यकारणलक्षणः। कर्ता कारयिता कार्यः कार्यकारणभावगः। कलानाथः कलातीतः काव्यनाटकबोधकः। कालहन्ता कालसाध्यः कालवक्तृप्रवर्तकः। कालाग्निरुद्रसन्दीप्तः कालान्तकभयङ्करः। खड्गीशः खड्गनाथश्च खड्गशक्तिपरायणः। गन्धर्वो दैत्यसंहर्ता गमागमविवर्जितः। घनश्यामो घनानन्दो घनधारा प्रवर्तकः। घनकर्ता घनत्राता घनबीजसमृद्धिदः। ओंकारबीजसाध्यक्ष नादवर्णनसाङ्गकः। चत्वारि वर्णरूपश्च चतुराश्रमनिश्चयः। छन्दसार छन्दकर्ता छन्दान्वयधारकः। छत्रसिंहासनाधीशो भक्तछत्रसमृद्धिमान्। जपो जप प्रियो जाप्यो जपसिद्धिप्रदायकः। जपसङ्ख्या जपाकारः सर्वमन्त्रजपप्रियः। झषरूपधरो देवो झषवृद्धिविवर्धकः। यमशासनकर्ता च यमपूज्यो धनाधिपः। टङ्कायुध शिवप्रीतो ठकारो लाङ्गलाश्रयः। डमरुप्रीतिडामर्यो तन्त्रडामरस्थापकः। ढकार ढवलाध्यानः पशुपाशविमोचकः। नवार्णव जपप्रीतः तन्त्रिविग्रहविग्रह। थकितश्चित्तचित्तस्थो दयारूपो दयाकरः। धनदो धननाथश्च धनधान्यप्रदायकः। नवरूपो नवश्रेष्ठो नरोत्तमनराधिपः। नरसंस्थानकर्ता च नरसर्वत्र व्यापकः। नादो नादप्रियो नाद्यो नादब्रह्माण्डपूरकः। नादज्ञानरतो नित्यो नादान्तपददायकः। पलरूपः पलातीतः पलाक्षरलक्षणः। फलसङ्ख्याक्षरो वर्णसङ्ख्यासङ्ख्यो यकारकः। फलदः फलदाता च फलकर्ता फलप्रियः। फलाश्रयः फलातीतः फलमुक्तिनिरञ्जनः। बलरूपो बलप्रीतो बलाश्रयनिराश्रयः। बलानन्दो बलग्रामो बलिशो बलनायकः। भविष्यज्ञो भयत्राता भयकर्ता भयारिहा। भावनारूपध्यानस्थो भावार्थफलदायकः। मानस्थो मनमध्यस्थो मनमानविवर्जितः। मनः सन्तापहर्ता च मनमानसमोहनः। मनः कल्पितकल्पस्थः कल्पनापूरणालयः। मनसङ्कल्पसङ्कल्पो मनसङ्कल्पपूरकः। मनः स्वच्छन्दकर्ता च छन्दमानसतोषकः। मानसो मानसाक्षिस्थो मानसोल्लासकारणः। मानातीतः स्वयं मान्यो भक्तानन्दः समाश्रयः। मनः कामादिवाचांशो मनोबुद्धिविवर्जितः। यशस्वी च यशः कर्ता यशेशो यशनायकः। यशमार्गो यशप्राप्तो यशमार्गसुदीपकः। रकाराग्निबीजस्थो रवलाख्यानकीर्तनः। रत्नप्रभा रत्नदीप्तो रत्नासुरवधोत्सवः। रतिनाथो रतिप्रीतो रतिलावण्यसुन्दरः। रमाप्रियकरो रम्यो रमा साम्य महोत्सवः। रत्नाचल निवासस्थो रत्नभूषणः भूषणः। रत्नेशो रत्नदाता च रत्नविक्रमविग्रह। लययोगो लयध्येयो लयसाधनसाधकः। लयालयजितो लभ्यो लब्धवाञ्छाप्रवर्तकः। वर्धमानो वर्धरूपो वृद्धिभक्तिप्रियोत्तमः। नवस्थो नवरूपस्थो नवक्रीडापरायणः। वयातीतो वयतृप्तो वरुणो वरुणालयः। वर्षाकालो वर्षरूपो वर्षान्तो वर्षणक्रमः। शक्तिरूपः शक्तिदाता सर्वशक्तिप्रतिप्रभुः। शक्तिनाथः शक्तिजितः शक्ति एव उपासकः। षण्मासायनकर्ता च विषुवादिविभावकः। ऋतुकर्ता ऋतुप्रीत ऋतुषड्ग्रहाश्रयः। सर्वत्रः सर्वदा पूज्यो सर्वपूजकरक्षकः। सर्वसौभाग्यनित्यस्थो नित्यार्चनरताश्रयः। सदाचाररतो नित्यो नित्याश्रयो निराश्रयः। सर्ववर्णमयो वर्णो वर्णधर्मपरायणः। सर्वज्ञः सर्वगः सर्वः सर्वजित् सर्वनायकः। सर्वान्तरः सर्वव्यापी सर्वकर्मप्रवर्तकः। सर्वार्थसाधकः साध्यः सिद्धिः साधनसाधकः। साधनोपायदाता च साधनाश्रेयदायकः। हयासन समारूढो हयनाथो हयाधिपः। हविर्भोक्ता हविः प्रीतो हव्यवाहन हव्यकृत्। लकारवर्णभेदस्थो लघुरूपो लघुप्रियः। स्थूलरूपः स्थूलकार्यः स्थूलस्थूलविशालकः। क्षमारूपो दयासिन्धुः क्षमालक्षणदायकः। क्षमाकारो क्षमानाथो क्षमापूरितलोचनः। क्षमाचिन्तनप्रीतस्थः क्षमासाधनसाधकः। क्षमावन्तातिप्रीतः क्षमासञ्चरणोन्मुखः। ओङ्कारमूलमन्त्रस्थो मातृकार्णवसम्भवः। मातृकाव्यापितः ब्रह्म मातृकासिद्धिदायकः। षट्चक्रभेदकर्ता च षट्चक्राश्रयदायकः। षट्चक्रामातृकाव्याप्तो षट्चक्रवर्णलक्षणः। मूलाधारनिवासश्च गणेशः सिद्धिदायकः। स्वाधिष्ठानो ब्रह्मरूपः प्रजाजननकारणः। मणिपूरे महाविष्णुः इच्छाशक्तिसमन्वितः। अनाहतो महादेवो द्रव्यशक्तिसमाहितः। जीवरूपो विशुद्धस्थो प्राणशक्तिसुखाश्रयः। हर्षार्गुरुरूपो सोऽहं मन्त्रार्धः स मन्त्रगः। सहस्रसारे सहस्राक्षः शीर्षपादसहस्रवान्। सहस्रायुधहस्तस्थो वर्णः साहस्रकर्णिकः। सञ्चिन्मय समाधिस्थो बिन्दुरूपः सुखाश्रयः। सर्वलक्षणसम्पन्नः सर्वत्रः सर्वतोमुखः। सर्वज्ञः प्रीतिचित्तोऽसौ सर्वज्ञानप्रियोत्तमः। सर्वसंस्थानदेवस्थः सर्वशक्तिसमन्वितः। सर्वेश्वरः सर्वकार्यः कार्यकारणनिर्जितः। ज्योतिरूपो जगत्साक्षी ज्योतिर्विज्योतिराश्रयः। ज्योतिर्लयो ज्योतिर्मूर्तिः ज्योतिः कर्ता जगाश्रयः। लिङ्गचिह्नित सर्वाङ्गो लिङ्गार्चन प्रियोत्तमः। एककालो द्विकालश्च त्रिकालः सार्वकालिकः। कालकर्ता कालनेमी कालसङ्ख्याख्यदीपकः। उपासक प्रियोपास्य उपासक प्रियङ्करः। महाकालो महारूपो महाशूरो महोत्सवः। महाभागो महावेगो महायोगो महानिधिः। महानिर्वाणरूपस्थः चित्तनिर्वाणदर्शकः। महाबोधो महायोद्धो स्वास्त्रपत्यस्त्रवर्षकः। महायागहविर्भोक्ता महाकर्मफलप्रदः। ब्रह्मयज्ञो ब्रह्मरूपश्च ब्रह्मण्यो ब्राह्मणोत्तमः। ब्रह्म कर्म क्रियासक्तः कर्म ब्रह्म स्वरूपकः क्षेत्रज्ञ क्षेत्रपालश्च क्षेत्रकीर्तनः वर्धनः क्षात्रधर्म प्रवीणश्च ख्यातिकर्ता क्षयातिगः विश्वरूपो विश्वकर्ता विश्वासफलदायकः मुनिध्येयो मुनित्राता मुनिमानसहंसगः इच्छाज्ञान क्रियातीत इच्छाज्ञान क्रियाश्रयः वाञ्छाकल्पलतारूपः कल्पना वाञ्छितप्रदः कल्पवृक्षः कल्पनस्थः कल्पनाकारमानसः कल्पकर्ता कल्पसाक्षी महाकल्पप्रवर्तकः सामगायनसुप्रीतः सामवेदः प्रवर्तकः वेदसारो वेदगम्यो वेदवेदाङ्गपारगः वेदान्तभाष्यरूपस्थो वेदान्तप्रीतिदायकः भाष्यलक्षणवेदान्तः सिद्धान्तः सर्वदर्शकः शास्त्रार्थशास्त्रकर्ता च शास्त्रमार्गः प्रवर्तकः शास्त्रशासनप्राप्तिस्थः शास्त्राधारो जगन्मयः अनन्तरूपः नित्यस्थः प्रकाशानन्दरूपकः अखण्डानन्ददाता च पूर्णानन्दस्वरूपवान् निराधारो निराकारो निर्मलो निर्मलाश्रयः निर्गुणो निर्गुणातीतो निष्कामो निरुपद्रवः नित्यमुक्तो निर्विकारो निःप्रपञ्चो निराश्रयः नित्यसिद्ध्यो नित्यसाध्यो नित्यानन्दः वरप्रदः निष्कारणो निष्कलङ्को निरूपाधिर्निरीश्वरः निर्भेदो निरहङ्कारो निश्चितो निरहङ्कृतिः निर्मोहो मोहनाशश्च निर्ममो ममताहरः निःपापः पापनाशश्च निक्रोधः क्रोधनाशनः निःसंशयः संशयज्ञो निर्लोभो लोकनाशकः निर्भावो भावनाशश्च निर्विकल्पो विकल्पहृत् निर्भेदो भेदहन्ता च निर्नाशो मृत्युनाशकः निन्दाद्वेषातीतकर्ता निन्दाद्वेषापहारकः गोपालो गोमतीप्रीतो गोधनाधिप ईश्वरः गोसाक्षी गोप्रवर्ता च गोरक्षको गुहाश्रयः ग्रहनक्षत्रसारस्थ सारक ज्योतिदायकः तारणाश्रयरूपस्थः तारणाश्रयदायकः तारको तारकः स्वामिन् तारणो तारणाश्रयः एकतारो द्वितारश्च त्रितारो मन्त्रकाश्रयः एकरूपो एकनाथो बहुरूपस्वरूपवान् लोकसाक्षी त्रिलोकेश त्रिगुणातीतमूर्तिमान् यज्ञप्रियो यज्ञकर्ता यजमान स्वरूपवान् यजुर्वेदो यजुः साक्षी यजुर्वेद हविः प्रियः बालतारुण्यरूपस्थो वृद्धरूपप्रदर्शकः अवस्थात्रयभूतस्थो अवस्थात्रयवर्जितः वाचा चत्वारि निर्माण्यो वाचातीत प्रकाशवान् वाच्यवाचकभावार्थो वाक्यार्थः प्रियमानसः महावाक्यप्रमाणस्थो महावाक्यार्थप्रबोधकः अर्थसाक्षी अर्थरूपो ज्योतिरूपः प्रकाशवान् जिताहारो जितक्रोधो जितमानसमानसः परमाणुः प्रमाणस्थो कोटिब्रह्माण्डनायकः श्रीकृष्ण द्वारकानाथो गोपिका भोगदायकः कंसारिः पूतना हन्ता संसारश्रमनाशकः मुकुन्दो मुक्तिदाता च मुक्तो मुक्तजनाश्रयः मुचुकुन्द वरप्रीतो दैत्यसंहारकारकः नादसक्तो नादकर्ता वेणुनादनतत्परः गोपिकामनसंहर्ता गोपबालकनायकः गोवर्धनधरो गुप्तो भावना गुप्तसंज्ञकः भावनापूरण श्रेष्ठो भावभावविवर्जितः नरनारायणो विष्णुः कार्याकारणरूपवान् कार्यसाक्षी कार्यरूपी कार्यकार्यः प्रवर्तकः पन्नगः पन्नगाधीशः पन्नगासनविग्रहः पञ्चाशद्वर्णपीठस्थो पञ्चाक्षररजप्रियः स्वरविकृतिकर्ता च स्वरातीतः स्वयं विभुः। स्वर्गतः स्वर्गतेर्दाता नियन्ता नियताश्रयः। भूमिरूपो भूमिकर्ता भूधरो भूधराश्रयः। भूतनाथो भूतकर्ता भूतसंहारकारकः। भूतवासो भूपतिश्च भूतभद्रप्रदायकः। भविष्यज्ञो भयत्राता भवदो भवहारकः। वरदो वरदाता च वरप्रीतो वरप्रदः। कूटस्थः कूटरूपस्थः त्रिकूटो मन्त्रविग्रहः। मन्त्रार्थो मन्त्रगम्यश्च मन्त्रांशो मन्त्रभागकः। सिद्धिमन्त्रः सिद्धिदाता जपसिद्धिस्वभागकः। नामातीतो नामरूपो नामरूपो गुणाश्रयः। गुणकर्ता गुणत्राता गुणितो गुणकारकः। गुणप्राप्तो गुणाधीशो गुणनिर्गुणहारकः। अकारमन्त्ररूपस्थो आकारातीतभावनः। परमेश्वर्यदाता च परमप्रीतिदायकः। परमः परमानन्द परानन्दः परायणः। वैकुण्ठः पीठरूपस्थो वैकुण्ठो विष्णुविग्रहः। कैलासवासी कैलासः शिवरूपिः शिवप्रदः। जटाजूटो भूषिताङ्गो भस्मधूसरभूषणः। दिग्वाससो भागसंज्ञो दिगन्तरनिवासकः। ध्यानकर्ता ध्यानमूर्ति धारणाधारणप्रियः। सत्त्वस्थ तत्त्वरूपस्थो तत्त्वातीतोऽतितत्त्ववित्। तत्त्वसाम्यस्त्वगम्यस्त्वतत्त्वार्थस्तत्त्वदर्शकः। तत्त्वासनस्तत्त्वमार्ग तत्त्वान्तस्तत्त्वविग्रह। तत्त्वेश्वरस्तत्त्वनाथ तत्त्वस्तत्त्वकारणः। दर्शनातीतगोदृश्यो दृश्योऽतीतोऽतिदर्शकः। दर्शनो दर्शनातीतो भावनातिस्वरूपधृक्। मणिपर्वतसंस्थानो मणिभूषणभूषणः। मणिप्रीतो मणिस्रष्टा मणिस्थो मणिरूपकः। चिन्तामणिगृहान्तस्थ सर्वचिन्ताविवर्जितः। चिन्ताक्रान्तो चित्तभक्तः चित्तज्ञ परचिन्तकः। अचिन्त्योऽचिन्त्यरूपश्च निश्चिन्त्यो निश्चयात्मकः। निश्चयो निश्चयाधीशो निश्चयात्मकदर्शकः। त्रिविक्रमस्त्रिकालज्ञः त्रिधामात्रः स्वयं विभुः। त्रिपुरान्तकसुप्रीतो गृहस्थो गृहवासकः। परब्रह्म पञ्चधामा परमात्मा परन्तपः। सर्वेश्वरः सर्वमयः सर्वसाक्षी विलक्षणः। मणिद्वीपो द्वीपनाथो द्वीपान्तो द्वीपरक्षकः। सप्तसागरकर्ता च सप्तसागरनायकः। महीधरो महीभरता महीपालो महीस्वकः। महीव्याप्तो व्यक्तरूपः सुव्यक्तो व्यक्तभावनः। सुवेशाढ्यः सुखप्रीतः सुगमो सुगमाश्रयः। नारसिंहो वीरसिंहो विराजो रञ्जनाश्रयः। तापत्रयाग्निसन्तप्तो समाह्लादनचन्द्रमः। तरुणस्तपसाराध्यः तन्मध्यस्तनोपः। पररूपः परध्येयः परदैवतदैवतः। ब्रह्मपूज्यो जगत्पूज्यो भक्तपूज्यो वरप्रदः। आश्विनी चाश्च कर्तारो भरणी भरणोत्सवः। कृत्तिका कृत्यरूपश्च रोहिणी बीजरोहकः। मृगशीर्ष मृगस्वामी आर्द्रा च आर्द्रचित्तकः। पुनर्वसु वसुप्रीतः पुष्य पुष्यार्क उत्तमः। आश्लेषाश्लेषनाशश्च मघा मघवगर्जकः। पूर्वापूर्व परदैवम् उत्तरा उत्तरोत्तरः। हस्तो हस्त क्रियाशक्तिः चित्र चित्र विचित्रगः। स्वाति स्वस्थ मनश्चैव विशाखा विषहारकः। अनुराधा राधिकेशो ज्येष्ठ ज्येष्ठ प्रियोत्तमः। मूलकन्द जगत्स्रष्टा पूर्वाषाढा धनाश्रयः। उत्तराषाढा उद्योगो श्रवणः श्रवणप्रियः। धनिष्ठा धनरूपश्च शततारकतारकः। पूर्वभाद्रप्रदा भद्रो उत्तरा भद्रदायकः। रेवतीरवलेशश्च सपिण्डाक्षरविग्रह। अद्वैतद्वैतचित्तस्थो द्वैताद्वैतविवर्जितः। अभेद्यः सर्वभेद्यश्च भेदभेदकबोधकः। लाक्षारसः सुवर्णाभो लक्ष्मणो लक्ष्मणाग्रजः। अयोध्यावासकर्ता च रामरूप नृपोत्तमः। धनुर्धरो धनुर्वेगो धनुर्भङ्गो धनुर्जितः। नृपरूपो नृपाधीशः प्लवङ्गमः प्रियोत्तमः। यागरक्षणकर्ता च हयमेध हविर्हविः। रावणान्तक रामश्च विभीषणवरप्रदः। दैत्यसंहारकर्ता च अवतार परो हरिः। सीतावरणकर्ता च सीताप्राणप्रियोत्तमः। संविदेशः संविदात्मा संविज्ञानप्रदायकः। संवित्कर्ता च भक्तश्च संविदानन्दरूपवान्। संशयातीत सर्वार्थः सर्वसंशयहारकः। निसंशय मनोध्येयः संशयात्मातिदूरगः। शिवमन्त्रः शिवप्रीतो दीक्षाशैवस्य भावुकः। भूपशिक्षाकृतो भूपो भूपभूपत्वदायकः। सर्वधर्मसमायुक्तः सर्वधर्मविवर्धकः। धर्मार्थकाममोक्षस्थश्चातुर्वर्गफलप्रदः। इच्छाज्ञानक्रियाकर्ता इच्छाज्ञानस्य साधकः। इच्छामय इच्छितश्रीः इच्छितार्थार्थनिश्चयः। रविवंशकुलोत्पन्नः सर्ववंशाधिकारणः। सर्वशास्ता सर्ववेत्ता सर्वभोक्ता स्वतृप्तिवान्। भक्तिभावावतारश्च भुक्तिमुक्तिप्रदायकः। भक्तसिद्धार्थसिद्धश्च सिद्धिबुद्धिप्रदायकः। वाराणसीवासदाता वाराणसीवरप्रदः। वाराणसीनाथरूपो गङ्गामस्तकधारणः। यमुनाप्रियवित्तश्च यमुनातीरवासकः। गङ्गाधरो गिरिपतिर्गजचर्मविभूषणः। पार्वतीशो पार्वतीशो पर्वतो पर्वतालयः। पर्वताश्रयकर्ता च लिङ्गपर्वतत्र्यम्बकः। द्वादश ज्योतिर्लिङ्गश्च सर्वलिङ्गस्वरूपवान्। लिङ्गदेहो लिङ्गकर्ता लिङ्गपूज्योऽतिदुर्लभः। रुद्रप्रियो रुद्रसेव्यो रुद्ररूपो विराटकृत्। माला रुद्राक्षभूषाङ्गो जपरुद्राक्षतोषकः। सत्यसिन्धु सत्यदाता सत्यकर्ता सदाश्रयः। सत्यसाक्षी सत्यलक्ष्मी लक्ष्म्यतीतो मनोहरः। जनको जगदाधीशो जननी जननीश्वरः। जगदो जगदाकारो जगद्रूपो जनाश्रयः। सृष्टिस्थितो सृष्टिरूपो स्थितिरूपो स्थितिप्रदः। संहाररूपो कालाग्निः कालसंहारकारकः। पञ्चवक्त्र पञ्चभूतस्त्रिनेत्रस्त्रिपुरारिहा। सप्तपातालपादस्थो महदाकाशः वीर्यवान्। जातवेदो महादेवः सद्यो जातः श्रुतिः स्मृतिः। स्रष्टा सृष्टिकर श्रेष्ठो जयिष्ठो जयवर्धनः। नागभूषो नागनाथो नागरूपो नागाधिपः। नागो नागक्रियो नाग्यो नागालय नागान्तकः। अमिता अमृताकारो अमृतामृतरूपगः। अमृताकारचित्तस्थो अमृतोद्भवकारणः। अमृताहार नित्यस्थो अमृत इव रूपवान्। अमृतांशो अमृताधीशो अमृतप्रीतिविवर्धनः। अनिर्देशो अहिशयो अनन्तो जगदाश्रयः। श्रेयदः श्रेयरूपश्च श्रेयतीतफलोत्तमः। उत्तमानुत्तमध्येयो ध्येयातीतोऽतिधेयकृत्। ध्रुवसंस्थानदाता च ध्रुवनिश्चयकारणः। निश्चयो निश्चयश्रेष्ठो निश्चयातीतनिश्चयः। निश्चयाश्चित्तरहितश्चित्तनिश्चयकारकः। सुरसः सुरसाक्षी च सारासारविचारणः। विचार्यमानमानस्थो विचारातीतधारणः। धारणातीतभावस्थो धारणाचयगोचरः। गोचरो गोचरातीतातीव प्रियगोचरः। प्रियातीत प्रियः स्वार्थः स्वार्थस्वार्थः फलप्रदः। अर्थार्थसाक्षिलक्ष्यांशो लक्षालक्षणविग्रहः। विग्रहो विग्रहानाथो भक्तनाथो जनार्दनः। जगदीशो जगत्राता जगन्मय जगद्गुरुः। गुरुमूर्ति स्वयं वेद्यो वेद्य वेदकरूपकः। रूपातीतो रूपकर्ता सर्वरूपार्थदायकः। अर्थदो अर्थमान्यश्च अर्थार्थी अर्थदायकः। अर्थांशो अर्थकर्ता च अर्थान्तर मनोगतः। मनोगतो मनस्वामिन् मनोबुद्धिपरायणः। बुद्धिप्रदो बुद्धिदाता विबुद्धो जनमानसः। मानसो मानसाकारो मनसातीतमानसः। सर्वमानस सम्पूर्णः पूर्णाश्रयः जगत्प्रभुः। विभवो वैभव श्रेष्ठो सर्ववैभवदायकः। चतुःषष्ठीकलाश्रेष्ठः सूत्रः षष्ठीकलालयः। पुराणश्रवणकालः पुराण पुरुषोत्तमः। पुरातनः पुराख्यातः पूर्वजः पूर्वपूर्वगः। मन्त्रतन्त्रार्थ सर्वज्ञः सर्वतन्त्र प्रकाशकः। तन्त्रवेत्ता तन्त्रकर्ता तन्त्रान्तरतिदायकः। तन्त्रगम्यस्तन्मात्रस्तन्त्रमन्त्रफलप्रदः। सर्वतन्त्रार्थ सर्वज्ञः तन्त्रराजः स्वतन्त्रगः। ब्रह्माण्डकोटिकर्ता च ब्रह्माण्डोदरपूरगः। ब्रह्मोपदेशदाता च ब्रह्मज्ञानपदायणः। जन्मकर्ता जन्मदाता जन्मकर्म फलप्रदः। जन्मनाशो जन्मवेद्यो जन्मान्तरनिवासकः। जगद्वन्द्यो जगत्पूज्यो जङ्गमो जङ्गमाश्रयः। जगदाधारकर्ता च जगदाधारणाकरः। नरनारी शरीरस्थो नरनारी स्वभावकः। हेतुभूतो हेतुरूपो हेतुसाधनवर्जितः। सर्वधातु स्वरूपस्थः सर्वधातु विवर्जितः। स्वयंभुः शम्भुरूपश्च सर्वसंशयहारकः। सोऽहं भाव स्वभावश्च सोऽहं रूपः प्रदर्शकः। सोऽहं सस्मीति नित्यस्थो सोऽहं हंस स्वरूपवान्। सोऽहं हंस स्वरूपश्च हंस विग्रह निःस्पृह। श्वास निःश्वास विश्वासः केदारो रवलेश्वरा। फलश्रुतिः अष्टाधिकसहस्रैस्तु नाम साहस्रमुत्तमं। कीर्तयन्ति सदा तेषामिच्छितार्थफलं लभेत्। एककालं द्विकालं वा त्रिकालं नित्यमेव च। शत्रुवस्तस्य नश्यन्ति क्षमारूपो भविष्यति। नित्यं सङ्कीर्तनासक्तः कीर्तयेत् पुण्यवासरे। सङ्क्रान्तौ विषुवश्चैव पौर्णिमास्यां विशेषतः। पौर्णिमास्यां रविवारे सप्तत्रिवारे पाठकः। स्वप्ने दर्शनमाप्नोति कार्यमार्गोऽपि दृश्यते। रविवारे दशावृत्त्या रोगनाशो भविष्यति। सर्वदा सर्वकार्येषु जपः सिद्धिश्च सर्वदा। धनार्थी धनमाप्नोति यशार्थी यशमाप्नुयात्। विद्यार्थी लभते विद्यां ज्ञानार्थी ज्ञानमाप्नुयात्। पुत्रार्थी लभते पुत्रं मोक्षार्थी मोक्षमाप्नुयात्। निष्कामं कीर्तयेन्नित्यं ब्रह्मज्ञानमयो भवेत्। बिल्वैर्वा तुलसीपत्रैश्चम्पकैः बकुलादिभिः। कल्हारैर्जातिकुसुमैरम्बुजैर्वा तिलाक्षतैः। एभिर्नाम सहस्रैस्तु अर्चयेद् भक्तिमान् नरः। कुलं तारयते तेषां कल्पकोटिसमन्वितः। षट्त्रिंशद्दिनपर्यन्तं त्रिरावृत्त्या पठेन्नरः। एकचित्तो अर्थयुक्तो सत्यवाक्सिद्धिनिश्चयः। द्विमासञ्च त्रिमासञ्च षण्मासम् एकभक्तितः। आयुः कीर्तिश्च ऐश्वर्यं प्राप्नोत्येव न संशयः। भूपो भूपत्वमाप्नोति वैश्यो धनपतिर्भवेत्। सस्यानि बहुशूद्रस्य निश्चितार्थेन सिद्ध्यति। यं यं वाञ्छति यो वर्णः सिद्धिर्भवति वाञ्छति। प्रातः स्नात्वा विधानेन नित्यकर्म समाप्य च। सम्यक् पूजाविधिः कुर्यान्नाम पाठस्तदन्तरं। पूजा कर्तुमशक्तोऽपि पूजाफलमवाप्नुयात्। ॐ श्री ब्रह्मांड पुराणे केदार महात्म्ये जमदग्नि अगस्ति संवादे जमदग्नि प्रोक्तं श्री केदार सहस्रनाम स्तोत्रम्। श्रीकेदारनाथ चरणार्पणमस्तु। शुभं भवतु। ॐ।